श्रीगणेशस्तोत्र श्रीगणेशाय नमः नारदुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्दकं लम्बोदरं च षष्ठं निकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं बालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्देयः पठे नरः न च विघ्नभयन्तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थि लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थि लभते गतिम् जपेद् गणपति षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिञ्च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवे सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनगणेशस्तोत्रम् सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः श्रीगणपति अथर्वशेष नमस्ते गणपतये ॐ भद्रं करणीभिः शृणुयाम देवः भद्रं पश्यमाक्षिभीर्य चत्रः स्थिरैरङ्गैस्तुष्टुवा सस्तनूभिः वृषे यदायुः ॐ स्वसि न इन्द्रो रुद्रशवाः स्वसि न पूषा विश्ववेदाः स्वसि न स्तार्शोऽ स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारं अवधातारम् अवाचानुमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणात्तात् अवचोद्धातात् अवात्तरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्त्वस्तिष्ठति सर्वं जगदिदं त्वयि लेमिष्यति सर्वं जगदिदं त्वयि प्रत्ययति त्वं भूमिरापो नलो निलो नवः त्वं चत्वारि वाग्पदानि त्वं गुणत्रयातीतः त्वम् त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायान्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म ऊर्भुवस्वरो गणादि पूर्वमुच्चार्य वर्णादि तदनन्तरम् अनुस्वारः परतरः अर्धे तुलसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्च अन्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धि सेषा गणेशविद्या गणकऋषिः नित्युद्गायत्री छन्दः गणपतीर्देवता ॐ गण् गन, गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रतं च वरदं हस्तैर्विभ्राणं मूषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे भक्तानुकम्पिनं देवं जगत्कारिणं मचुतम् आविर्भूतै च श्रुष्टयादौ प्रकृतिः पुरुषात्परम् एवं ध्यायाति यो नित्यं स योगियोगिनान्वरः नमो व्रातपतये नमो गणपतये नमा प्रथमपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ भद्रं कर्णीभिः शृणुयाम देवः भद्रं पश्यमाक्षिभीर्य चत्रः स्थिरैरङ्गैस्तुष्टुवासस्तनुभिषे मेवहितं यदायुः ॐ स्वसिनयि न्द्रो रुशवाः स्वसि न पूषा विश्ववेदाः स्वसि न सार्शो अनिष्ठनी स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः श्रीशिवरुद्राष्टकम् नमामि शमीशाननिर्वाणरूपं विभुं व्यापकम्रं मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीयं चिदाकाशमाकाशवासं भजेहं गिराकार मोङ्कारमूलं तुरीयं गिराज्ञानकोती मीशं गिरीशं कराला महाकालकालं कृपालं गुणागार संसारपारं नतोऽहं तुषाराद्रिसङ्काशगौरं गभीरं मनोभूतकोटिप्रभा श्रीशरीरं स्फुरन्मौलिकल्लोलिनी चारुगङ्गा लसद्बालबालेन्दुकण्ठे भुजङ्गा चलत्कुण्डलं ब्रो सुनेत्रं विशालं प्रसन्नानलकण्ठं दयालं मृगाधीशचर्माम्बरं मुण्डमालं प्रियशङ्करं सर्वनाथं भजामि प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डम् अजम्भानुकोटिप्रकाशं त्रयः त्रयशूलनिर्मूलनं शूलपाणिं भजेऽहं भवानी पतिं भावगम्यं कलातीतकल्याणकल्पान्तकारी सदा सच्चिदानम् ददाता पुरारी चिदानन्दसन्नोऽहमोहापहारी प्रसीद प्रसीदप्रभोमन्मथारी प्रसीद न यावत् उमानाथ पादार भजन्ती लोके परेवानराणां न तावत् सुखं शान्ति सन्तापनाशम् प्रसीद प्रभो सर्वभूताधिवासं न जानामि योगं जपं नैव पूजा न तोऽयं सदा सर्वदा शम्भु जरा जराजन्म दुःखौ गतातप्यमानं प्रभो पाह्यापन्नमामीशशम्भो रुदाष्टकम् इदं नरा भक्त्या तेषां शम्भो प्रसीदति इति श्रीगोस्वामी तुलसीदासकृतं श्रीरुद्राष्टकम् सम्पूर्णम् श्रीशिवरक्षास्तोत्र श्रीगणेशाय नमः विनियोगः ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्यऋषिः श्रीसदाशिवो देवता अनुष्टुच्छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे विनियोगः ॐ श्रीशिवरक्षास्तोत्रं चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दश शिवरक्षां पठेन्नरः गङ्गाधर शिरः पातु नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्या स्त्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्याम् विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुद्धाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् इति श्रीयाज्ञवल्क्य प्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्